अगर पूर्व जन्मों का बल न हो तो यह स्तोत्र आप तक नहीं पहुंच सकता। अगर पहुंच भी गया हो तो आप सुन नहीं सकते। श्री राम को धन्यवाद करिए, आप चुने गए हैं। अंत तक श्री राम के दिव्य 108 नामों वाला यह स्तोत्र अवश्य सुने। इस स्तोत्र को अगर आप प्रतिदिन सुनते हैं तो आपका जीवन कितना बदलेगा, आप इसकी कल्पना भी नहीं कर सकते। यह साधारण नाम नहीं, स्वयं ब्रह्मांड नायक राजा राम के दिव्य नाम है। श्री राम के उपासक हो तो अवश्य सुनिएगा। ऐसे रहस्यमय और दिव्य स्तोत्र स्तुतियां हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा। वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में जय श्री राम कमेंट करना न भूलें। ऐसे रहस्यमय और दिव्य स्तोत्र अपने संबंधी जनों से शेयर अवश्य करें, यह पुण्य का कार्य है। आइए सुनते हैं श्री राम अष्टोत्तर शतनाम स्तोत्रम। ॐ श्रीराम अष्टोत्तरशतनाम स्तोत्रम्। अथ ध्यानम्। श्रीराघवं दशरथात्मजम् प्रमेयम् सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायताक्षम् रामन्निशाचरविनाशकरन्नमामि। श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जयित्रो जितामित्रो जनार्दनः विश्वामित्रप्रियोदान्तः शरणत्राणतत्परः वालीप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसलेयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरको दण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यमहादर्पदलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रुक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगो महोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः अनादिरादिपुरुषः महापुरुष एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो स्मिताभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासाधनुर्धरः सर्वयज्ञाधिपो यज्वा जरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वापगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जयित्रो जितामित्रो जनार्दनः विश्वामित्रप्रियोदान्तः शरणत्राणतत्परः वालीप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसलेयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरको दण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यमहादर्पदलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम्
दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रुक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रा पुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगो महोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः अनादिरादिपुरुषः महापुरुष एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो स्मिताभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासाधनुर्धरः सर्वयज्ञाधिपो यज्वाजरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वापगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जयित्रो जितामित्रो जनार्दनः विश्वामित्रप्रियोदान्तः शरणत्राण तत्परः वालीप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसलेयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरको दण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यमहादर्पदलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रुक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रा पुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगो महोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः अनादिरादिपुरुषः महापुरुष एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो स्मिताभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासाधनुर्धरः सर्वयज्ञाधिपो यज्वाजरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वापगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जयित्रो जितामित्रो जनार्दनः विश्वामित्रप्रियोदान्तः शरणत्राण तत्परः वालीप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः
कौसलेयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरको दण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यमहादर्पदलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रुक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगो महोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः अनादिरादिपुरुषः महापुरुष एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो स्मिताभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः सर्वयज्ञाधिपो यज्वाजरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वापगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जयित्रो जितामित्रो जनार्दनः विश्वामित्रप्रियोदान्तः शरणत्राण तत्परः वालीप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसलेयः खरध्वंसी विराधवधपण्डितः विभीषणपरित्राता हरको दण्डखण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यमहादर्पदलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको धन्वी दण्डकारण्यकर्तनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः रुक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगो महोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकफलः स्मृतसर्वाघनाशनः अनादिरादिपुरुषः महापुरुष एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्त्रो स्मिताभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासा धनुर्धरः सर्वयज्ञाधिपो यज्वाजरामरणवर्जितः शिवलिङ्गप्रतिष्ठाता सर्वापगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रहः परं ज्योतिः परं धाम पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः। ॐ श्रीपद्मपुराणे उत्तरखण्डे श्रीरामष्टोत्तरशतनाम स्तोत्रम्।